Vanakkam students, now we are going to discuss the question and answers of 6th lesson, Dheerashchoraha. First question, Bukkundaha kutra asit? Bukkundaha kutra asit? Dharanagare, Vidarbhanagare, Dwarakanagare. Yes, correct answer is Dharanagare. Bukkundaha कस्य गृहे भूषणानि चोरितवान्? भुक्कुण्डः कस्य गृहे भूषणानि चोरितवान्? वणिजः, धनिकस्य, दरिद्रस्य? Yes, correct answer is वणिजः. चोरः कैः राजसभाम् आनीतः? चोरः कैः राजसभाम् आनीतः? आरक्षकैः, जनैः, पौरैः? Yes, correct answer is आरक्षकैः. राजा किं दण्डम् आदिष्टवान्? राजा किं दण्डम् आदिष्टवान्? अपराधदण्डं, वधदण्डं, कारागृहवासं? Yes, correct answer is वधदण्डं. सन्तुष्टः राजा चोराय किम् अदात्? सन्तुष्टः राजा चोराय किम् अदात्? वित्तं, ग्रामं, राज्यं? Yes, correct answer is वित्तं. त्यक्तचौर्यः भुक्कुण्डः राज्ञः डैश अभूत्? त्यक्तचौर्यः भुक्कुण्डः राज्ञः डैश अभूत्? प्रीतिपात्रः, अप्रीतिपात्रः, रिपुः? Yes, correct answer is प्रीतिपात्रः.